श्रीमात्रे नमः अङ्गं हरेः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गलेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताय मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमत्रपाप्रणिहितानि गतागतानि मालादृसौर्मधुकरेव सा मे श्रियं दिशतु सागरसम्भवायाः आ मेलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनिकपक्ष्मनेत्रम् हूत्यै भुजङ्गाङ्गनाय बाह्वन्तरे मधुजितश्रितकौस्तुभेय हारावळीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाः कालाम्बुदाळि ललितो रसिकैटभारे धाराधरि स्फुरति या तटिदङ्गने वा मातुः समस्तजगता भद्राणि दिशतु भार्गवनन्दनाय प्राप्तम् पदम् प्रदमथ भाजि यत्प्रभावात् मन्मथेन मय्यापतेत तदिह मन्दरमीक्षनाथम् मन्दाल संच मकरालय कन्यकाय विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकम् मुरविद्विषोऽपि ईषन्निषीथतु मईक्षणमीक्षनाथम् इन्द्रीव ष्टा विशिष्टमतयोऽपि ययादयाधदृष्ट्या सुलभं लभन्ते दृष्टिप्रहुस्तकमलोदर दित्तिरिष्टा पुष्टिम् कृशिष्ट मम पुष्करविस्तराय दत्यादयानुपवनो द्रविनाभुधारा अस्मिन् किञ्चन विहङ्गसि सौविशन्ने दद्यादयानुपवनो द्रविणा भोदारा अस्मिन्न किञ्चन विहङ्गसि सौविशन्ने दुष्कर्म घर्म अपनीय संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्ये श्रुत्यै नमोऽस्तु सुभकर्मफलप्रसूत्ये रत्यै नमोऽस्तु रमणीय गुणानवायै सित्यै नमोऽस्तु शतपत्र पुष्ट्ये नमोऽस्तु पुरुषोत्तमवल्लभायै नमोस्तु नालीकनिभाननाय नमोऽस्तु दुग्धोदधिजन्मभूम्ये नमोस्तु सोमामृतसोदराय नमोऽस्तु नारायणवल्लभाय ना नमोस्तु हे माम्बुजपीठिकायै नमोस्तु भूमण्डलनायिकायै नमोस्तु देवादिदयापरायै नमोस्तु शाङ्गायुधवल्लभायै नमोऽस्तु देव्ये भृगुनन्दनायै नमोऽस्तु विष्णोरुरसि स्थिता नमोऽस्तु नन्दात्मजवल्लभाये सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरितो धरणोद्यतानि मामेव मातरणि सङ्कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोतिवचनाङ्गमानसैः त्वा भजे सरसिजनिलये सरोजहस्ते धवल तम सुखगंधमशोभे भगवती हरिवल्ल मनोजे त्रिभुवन भूतिक प्रसिद मह्यम भगवती हरिवल्लभे मनोज्ञे त्रिभुवन भूतिकर प्रसीद मह्यम दिग्गस् कनककुम्भमुखावसृष्टः स्वर्वाहिनी विमलचारुजलप्लुताङ्गीं प्रातन्नमामि जगतां जननीम् अशेषलोकाधिनाथ गृहिणीम् अमृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम् अकिञ्चनाम् प्रथमं पात्रम् अकृत्रिमं दयाः स्तुवन्थे स्तुतिभिरमोभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमा गुणाधिका गुरुतरभाग्यभागिनः भवन्ति ते भुवि भाविता